श्रीगणेशाय नमः। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाया सर्वकर्मावरोधका लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजा कुजो भौमो मुदितो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारका हृष्टे कर्तापहर्ता च सर्वकामफलप्रदा एतानि कुजनामानि नित्यं यश्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सलः त्वां नमामि ममाशेष मृडमाशो विनाशयः ऋणरोगादिदारिद्र्येचानेजपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तो चितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हर्षि तत्क्षणात् विर्णचक्रविष्णूनां मनुष्याणां तु का कथा तेन तं सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयातः एभिर्द्वादशभिः श्लोकैर्य स्तोत्री च धरासुतं महतीं श्रियमाप्नोति यपरो धनदो युवा इति श्रीस्कन्दपुराणे भार्गवप्रोक्तं ऋणमचकमङ्गलस्तोत्रं सम्पूर्णम्।